सूर्य ग्रह समस्त ग्रहों के देवता प्रधान ग्रह माने जाते हैं। इतना ही नहीं, श्री सूर्य प्रसन्न हो जाए तो यश, प्रतिष्ठा, वैभव आदि समस्त सुख, शांति, समृद्धि की संपदा की प्राप्ति होती है। और सूर्य के रुष्ट होते संतान आदि में पीड़ा और कई प्रकार की अन्य पीड़ाओं की अनुभूति भी होती है। जब भी कभी महादशाधिपति, अंतर्दशाधिपति या किसी भी प्रकार की पीड़ा सूर्य के कारण हो रही हो, तब सूर्य कवच के नित्य पाठ से आपके जीवन में समस्त मंगल की कामना वृद्धि होती है और समस्त अमंगलों का नाश होता है। अतः इस सूर्य कवच का पारायण जब कभी भी महादशा के रूप में या अंतर्दशा के रूप में, प्रत्यंतर दशा के रूप में, सूक्ष्मांतर दशा के रूप में या प्राणांतर दशा के अधिपति के रूप में सूर्य उपस्थित हो या गोचर भाव से सूर्य पीड़ादायक हो, तो इस समय जरूर सूर्य कवच का पारायण करें। श्री सूर्य कवचम। श्री सूर्य उवाच सांब सांब महाबाहो शृणु मे कवचम शुभम त्रैलोक्यमंगलम नाम कवचम परमाद्भुतम यज्ञात्वा मंत्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवत्। पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवाप्तवान् कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुप् उदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेश विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु बालकं सूर्यो व्यान्नयनद्वन्द्वम् आदित्याकर्णयुग्मकं ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरः चंद्रबिंबं विंशदाद्यं पातु मे गुह्यदेशकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः शिवो वाणी समायुक्तो वामाक्षी बिन्दुभूषितः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः गुह्याद्गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः श्रीपदं कान्तिदं नित्यं धनारोग्यविवर्धनम् इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभम् त्रिसन्ध्यं यः पठेन्नित्यमरोगी बलवान् भवेत् कुष्ठादिरोगशमनं महाव्याधिविनाशनं तत्तत्सर्वं भवेत् तस्य कवचस्य च धारणात् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते ब्रह्मराक्षसवेताला न द्रष्टुमपि तं क्षमाः भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः भूर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमैः दूरादेव पलायन्ते तस्य संकीर्तनादपि त्रिलोहमध्यगं कृत्वा धारये दक्षिणे करे रविवारे च संक्रांत्यां सप्तम्यां च विशेषतः धारयेत् साधकः श्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमन्त्रकं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। श्रीसूर्य उवाच सांब सांब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतम् यज्ञात्वा मंत्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवत्। पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवाप्तवान्
कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुप् उदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेश विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु बालकं सूर्यो व्यान्नयनद्वन्द्वम् आदित्यकर्णयुग्मकं ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरः चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः शिवो वाणी समायुक्तो वामाक्षी बिन्दुभूषितः शीर्षादिपादपर्यन्तं सदा पातु मनोत्तमः गुह्याद्गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः श्रीपदं कान्तिदं नित्यं धनारोग्यविवर्धनम् इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभम् त्रिसन्ध्यं यः पठेन्नित्यमरोगी बलवान् भवेत् कुष्ठादिरोगशमनं महाव्याधिविनाशनं तत्तत्सर्वं भवेत् तस्य कवचस्य च धारणात् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते ब्रह्मराक्षसवेताला न द्रष्टुमपि तं क्षमाः भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः भूर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमैः दूरादेव पलायन्ते तस्य संकीर्तनादपि त्रिलोहमध्यगं कृत्वा धारये दक्षिणे करे रविवारे च संक्रान्त्यां सप्तम्यां च विशेषतः धारयेत् साधकः श्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमन्त्रकं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि श्रीसूर्य उवाच साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवत् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवाप्तवान् कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुप् उदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेश विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु बालकं सूर्यो व्यान्नयनद्वन्द्वम् आदित्यकर्णयुग्मकं ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरः चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः शिवो वाणी समायुक्तो वामाक्षी बिन्दुभूषितः शीर्षादिपादपर्यन्तं सदा पातु मनोत्तमः गुह्याद्गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः श्रीपदं कान्तिदं नित्यं धनारोग्यविवर्धनम् इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभम् त्रिसन्ध्यं यः पठेन्नित्यमरोगी बलवान् भवेत् कुष्ठादिरोगशमनं महाव्याधिविनाशनं तत्तत्सर्वं भवेत् तस्य कवचस्य च धारणात् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते
ब्रह्मराक्षसवेताला न द्रष्टुमपि तं क्षमाः भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः भूर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमैः दूरादेव पलायन्ते तस्य संकीर्तनादपि त्रिलोहमध्यगं कृत्वा धारये दक्षिणे करे रविवारे च संक्रांत्यां सप्तम्यां च विशेषतः धारयेत् साधकः श्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमन्त्रकं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि श्रीसूर्य उवाच साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतम् यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवत् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवाप्तवान् कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुप् उदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेश विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु बालकं सूर्यो व्यान्नयनद्वन्द्वम् आदित्यकर्णयुग्मकं ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरः चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः शिवो वाणी समायुक्तो वामाक्षी बिन्दुभूषितः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः गुह्याद्गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः श्रीपदं कान्तिदं नित्यं धनारोग्यविवर्धनम् इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभम् त्रिसन्ध्यं यः पठेन्नित्यमरोगी बलवान् भवेत् कुष्ठादिरोगशमनं महाव्याधिविनाशनं तत्तत्सर्वं भवेत् तस्य कवचस्य च धारणात् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते ब्रह्मराक्षसवेताला न द्रष्टुमपि तं क्षमाः भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः भूर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमैः दूरादेव पलायन्ते तस्य संकीर्तनादपि त्रिलोहमध्यगं कृत्वा धारये दक्षिणे करे रविवारे च संक्रांत्यां सप्तम्यां च विशेषतः धारयेत् साधकः श्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमन्त्रकं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि श्रीसूर्य उवाच साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतम् यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवत् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवाप्तवान् कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुप् उदाहृतः
श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षेश विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु घृणिर्मे पातु भालकं। सूर्यो व्यान्नयनद्वन्द्वम् आदित्याकर्णयुग्मकं। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरः। चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम्। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः। शिवो वाणी समायुक्तो वामाक्षी बिन्दुभूषितः। शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः। गुह्याद्गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः। श्रीपदं कान्तिदं नित्यं धनारोग्यविवर्धनम् इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभम्। त्रिसन्ध्यं यः पठेन्नित्यमरोगी बलवान् भवेत्। कुष्ठादिरोगशमनं महाव्याधिविनाशनं तत्तत्सर्वं भवेत् तस्य कवचस्य च धारणात्। बहुना किमिहोक्तेन यद्यन्मनसि वर्तते। ब्रह्मराक्षसवेताला न द्रष्टुमपि तं क्षमाः। भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः भूर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमैः दूरादेव पलायन्ते तस्य संकीर्तनादपि। त्रिलोहमध्यगं कृत्वा धारये दक्षिणे करे। रविवारे च संक्रान्त्यां सप्तम्यां च विशेषतः धारयेत् साधकः श्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं। शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः। अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमन्त्रकं। कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितं। सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। श्रीसूर्य उवाच साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं। त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतम्। यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं। यद्धृत्वा च महादेवो गणानामधिपो भवत्। पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा। एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवाप्तवान्। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुप् उदाहृतः। श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षेश विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु घृणिर्मे पातु भालकं। सूर्यो व्यान्नयनद्वन्द्वम् आदित्याकर्णयुग्मकं। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरः। चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम्। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः। शिवो वाणी समायुक्तो वामाक्षी बिन्दुभूषितः। शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः। गुह्याद्गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः। श्रीपदं कान्तिदं नित्यं धनारोग्यविवर्धनम् इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभम्। त्रिसन्ध्यं यः पठेन्नित्यमरोगी बलवान् भवेत्। कुष्ठादिरोगशमनं महाव्याधिविनाशनं तत्तत्सर्वं भवेत् तस्य कवचस्य च धारणात्। बहुना किमिहोक्तेन यद्यन्मनसि वर्तते।
ब्रह्म राक्षस वेताला न द्रष्टुमपि तं क्षमाः भूत प्रेत पिशाचाश्च यक्ष गंधर्व राक्षसाः भूर्जपत्रे समालिख्य रोचना गुरुकुंकुमैः दूरादेव पलायन्ते तस्य संकीर्तनादपि त्रिलोहमध्यगं कृत्वा धारये दक्षिणे करे रविवारे च संक्रांत्यां सप्तम्यां च विशेषतः धारयेत् साधकः श्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमन्त्रकं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। श्रीसूर्य उवाच साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतम् यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवत् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवाप्तवान् कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुप् उदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्य मोक्षेश विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु बालकं सूर्यो व्यान्नयनद्वन्द्वम् आदित्यकर्णयुग्मकं ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरः चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः शिवो वाणी समायुक्तो वामाक्षी बिन्दुभूषितः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः गुह्याद्गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः श्रीपदं कान्तिदं नित्यं धनारोग्यविवर्धनम् इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं त्रिसन्ध्यं यः पठेन्नित्यमरोगी बलवान् भवेत् कुष्ठादिरोगशमनं महाव्याधिविनाशनं तत्तत्सर्वं भवेत् तस्य कवचस्य च धारणात् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते ब्रह्म राक्षस वेताला न द्रष्टुमपि तं क्षमाः भूत प्रेत पिशाचाश्च यक्ष गंधर्व राक्षसाः भूर्जपत्रे समालिख्य रोचना गुरुकुंकुमैः दूरादेव पलायन्ते तस्य संकीर्तनादपि त्रिलोहमध्यगं कृत्वा धारये दक्षिणे करे रविवारे च संक्रांत्यां सप्तम्यां च विशेषतः धारयेत् साधकः श्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमन्त्रकं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ओम शांति शांति शांति। श्री सूर्यनारायणार्पणमस्तु।